निहंगिने शतपते तस्कराणां पदे नमः ममज्जये परिवञ्जयेताय पदे नमः निजहरवे परिदरायारण्यानां पदे नमः मृगाविभ्यः कागुन्दजा सदापदे नमः वासुभ्यः तन्मुकुन्दानां पदे नमः वट्नेजनायकृतिनायकृञ्जानां पदे नमः शवद्वादन्भाविभ्यः च वणमन्वादन्वाणे भ्यः तद्दतानेभ्यः च वणमन्वायत्तद्भ्यः च वणमन्वात्यद्भ्यः इत्यद्भ्यः च वणमन्वाधीनेव ध्यानेव च वणमन्वसुभद्भ्यः जाग्रत् च वणमन्वत्यक्षद्दादावद्भ्यः च वणमन्वद्भाभ्यः च वणमन्वा अक्षयभ्यः भवदिभ्यः च वणमानमाभ्यादनेभ्यः विविध्यन्तेभ्यः च वणमन्वगणाभ्यः त्रिपदेभ्यः च वणमन्वाकृतेभ्यः कृतपदेभ्यः च वणमन्वा प्रादेभ्यः प्रातपदेभ्यः च वणमन्वा गणेभ्यः क्रमदेभ्यः च वणमन्वा विरोभ्यः ईश्वरोभ्यः च वणमन्वा महाभ्यः कुलगेभ्यः च वणमन्वा अतिभ्यः देभ्यः च वणमन्वा तेभ्यः अथमनिभ्यः च वणमन्वा सेनाभ्यः सेनाभ्यः च वणमन्वा नमः तत्रमेहन्द्रेभ्यः च वणमन्वा तक्षभ्यः च वणमन्वा कुलालेभ्यः कर्मालेभ्यः च वणमन्वा पञ्चट्टेभ्यः इषादेभ्यः च वणमन्वा ऋग्भ्यः च वणमन्वा मृगयेभ्यः षडेभ्यः च वणमन्वा सप्तमदिभ्यः च वणमः भवाय च रुद्राय च सर्वाय च भगवते नमो नीलग्रीवाय च गन्धः सर्वकपत्रे च भद्रगैधाय च मत्कत्राक्षाय च शतधन्वने च नमः गिरिजाय च ज्येष्ठाय नमः वेदस्तवाय च शवते च नमः तत्वाय च वामनाय च नमः बृहदे च वर्षीयते च नमः वृद्धाय च संवृद्धने च नमः गिराय च ब्रह्माय च नमः आदिवेदाय च वज्राय शीघ्राय शीघ्राय ओम्याय च संध्याय पत्राय च दिव्याय नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च आपरजाय च नमः मध्यमाय च कन्याय च कन्याय च प्रत्याय च अप्याय च प्रसिद्ध्याय पायाम्याय च क्षम्याय च गद्याय च गद्याय च स्वाक्याय च अवजान्याय च भवन्याय च गच्छाय च प्रवाय च प्रदेशवाय च आचराय च आचरणाय पशोराय च वकुन्दते च नमः अर्पणे च वरोधने च नमः पिन्मणे च कवचने च नमः कृताय च सुरसेनाय च नमः रुद्रभ्याय च अनन्याय च नमः रुद्राय च सुदाय च दोनाय च परिहिताय च नमः हिंगिनाय च हृदय च तेष्टाय च आयुधने च नमः स्वायधाय च धन्वने च नमः सत्याय च वत्याय च काट्याय च देव्याय च सोद्याय च रस्याय च वनाद्याय च इंद्राय च गोप्याय च आट्याय च मत्स्याय च आट्याय च मैक्याय च इंद्राय च इंद्राय च रस्याय च भवात्याय च एकमेव भवात्सभ्याय च महात्माय च वैश्वाय च रुद्राय च शर्माय च सर्वाय च मुद्राय च भीमाय च नमः ग्रहेवताय च दोरेवताय च नमः हन्त्रे च हरिये च नमः ऋक्षेभ्यः हरियेभ्यः नमः ताराय नमः तमवे च वयोभवे च नमः ग्राय च मनस्कराय च मनजिवाय च शिवधराय च नमः दैत्याय च गव्याय च वार्याय च वार्याय च अमृतराय च अमृतराय च दाग्याय च दास्याय च भैरवैज्ञाय च नमः शिवत्याय च प्रवाक्याय च हिरण्याय च प्रवत्याय च मूलाय च अक्षयाय च नमः गौत्रे च भरत्याय च गोट्याय च कित्याय च तर्प्याय च केश्याय च काट्याय च करेक्टाय च नमः हृदयाय च विष्टाय च नमः पागम संज्ञाय च रजस्याय च शक्याय च हरित्याय च वलोप्याय च वलोप्याय च ओम्याय च सोम्याय च अन्याय च वनोद्याय च भगवानाय च अभिक्तये च नमः कितये च प्रकृतिये च गिरिकेभ्यः देवानागमदेभ्यः नमः क्षणकेभ्यः नमः च सत्येभ्यः नमः वेदेभ्यः नमः नित्येभ्यः द्राभ्ये दलपदे दरिद्रण्डलहिताय एषां पुरुषाणाम् एषां पुरुषाणामभेर्मा रोमायेषां किञ्चनामोदयाधे रुद्रशिवा धवाजवा विद्वाहपडति शिवा रुद्रशपडति ध्यानपडतिपदेः मागमुद्राय तपसे कुप्तनेः क्षयन्तीराय प्रमराय हेमदिवधानतपदे जलपदे वट्टुं वट्टङ्ग्रावे अस्मिन्नहारं नृढाला रुद्रोदरमैक्षति क्षयन्तीराय नमसाविदेवदेश्च देवात्मराय देवता ततश्च तरुत्रमणीतौ मानामहान्तमद्मानर्वहमानक्षतपदमानकृतं मानावदेवपितर मातमातरं प्रियामानतनुवानत्रेजिरः मानन्तौकेतनयमानायुषमान् अगाढमान् अत्रेजिरः निरान्मानात्रिपामिदावदिष्पन् धनुदावदेवदे आरात्य गोग्नोदुवन् शक्ने क्षयन्तीराय उत्तदेतो रक्षात् नादिदेव पुरोहितात् चतुर्भ्राः सुखेतनरङ्गत्रतम्यवाणं बृहन्न भीममवात्तमुक्रमृटादिन्द्रेन्द्रतवाणं नेन्द्यात्मनं द्विजनाः परिणो रुद्रशेन्द्रमणत्वमित्रषट्चन्द्रमिन्द्रहायोः अवत्तिरामगवद्वस्त्रक्षमेतो तगैतनविनावेणुत्रमदुपतिवाडसमणापव परमेक्षायनदाय कृत्यपदानाथर्विनागमप्रदागे हेकिन्द्राय युवत्यत्वः याते गत्रमेजान्यवत्पदवत्ताः गत्राणगत्रलाभागवतवेदा तासामीहा नामत्राजे नमकागदे गत्राणगत्रयत्र अधिपुम्याः त्रेषागुदात्राजनमानमदे अप्यमहात्मवेन्द्र केपवाधे निरग्रीवा सिद्धिकण्डाः द्वारककृपाटाः निरग्रीवा निरग्रीवादिगहर्ता उग्रपुत्राः एकपिन्द्राः निरग्रीवाविलोक्ताः हे भवताडावदेवदिगदिगन्द्रः हे अन्येषुद्यदिपात्रेण विपदर्गाणे प्रदामद्रक्षाय नमदाविदः हे चित्तानन्दगामदाभिषेकिणः हे दावन्दस्य भोयागम् दश्यन्तु समुद्राविदत्रेदेशाकुलगात्राजिननिर्माणपदे
अस्मि महत्तवे हेतक्रमादि निरग्निमादिगण्डाः प्रभातकर्तपाण्डवाः निरग्निमादिगण्डादकुपुत्रावत्राः एकत्रपितराः निरग्निमाविलागताः एवोदानहंतिमुनियोजिकातिपुत्राः एकत्रयोजनपात्रेणोदकराः एवदामदर्काय वदामिदाय दित्तारमुद्रकामदानविघ्नः एतावन्तशवोयागुप्तजनत्रावतत्तने जैडाकुलत्राजनोत्मानमुनिर्माद्रेभ्यः प्रतिज्ञामेयदर्के एदिवेढां नम्मादवर्णवर्णवत्तेभ्यः दक्षिणादिशप्रति चेतसादे चेतसाताते ब्रह्मतेनामृतेन्द्रपा अष्टराद्वैतलं वाजम्बेदामेन्द्रं भगवनामेन्द्रवट्टातनं रुवान्द्रान्तं प्रवदान् योत्रात्मव्यां च वोडदरे योत्रां स्वावराजस्मन्त्राणमोदर्वायवत्त क्षकेर्वडदच्चक्वाः वेदोः प्रसादर्वाः वेदोदच्चायमे अस्तवगाने विभुत्रायमे कृपया राजत्वामि वर्षणाय देवत्रमय दमादमत्यवत्यान् वेदाने कित्यवैया सर्वाणवेदमे तमे स्वाहा तमे स्वाहा ओम नमो भगवते रुद्राय वाहे प्राणानानन्दरुद्रमा तदगा तेनान्यनाः व्यात्मात्मरुद्राय वाहे सदा दिवो मकावट्टो सदादे मोदन्मग्रा दिन्नय माते विरागनं मादतमे प्रपञ्चमे प्रैवेत प्रदनतमे धीरतमे कृततमे तरातमे लोकतमे द्रावतमे ददतमे ज्योतितमे द्वातमे प्राणतमे बाणतमे व्याणतमे सप्तमे नत्तमे मादीतमे प्रवाक्षमे गुणतमे नक्षत्रमे द्रोत्रण्यमे अक्षत्रमे बलनमे मोदतमे जगतमे आयतमे निरात्मा आत्मातमे दणोतमे धर्मतमे परमतमे गाणतमे ताणतमे प्रवगमतमे शरीराणतमे जय मुनिमुन्नतमे भामतमे मतमे मतमे जयवातमे महिमातमे हरिमातमे सुमातमे अट्वातमे रागयातमे उद्धतमे प्रत्यतमे सत्यतमे श्रद्धातमे जगतमे धनतमे वचतमे दृष्टतमे क्रीडातमे मोदतमे जातंतमे विश्वानंदमे संकृतमे कृतमे वेतमे वेतमे मोदतमे भविष्यतमे जगतमे जगतमे भक्ततमे भक्तितमे सत्यतमे गुप्ततमे मुदितमे जुमदितमे संजमे यतमे कामतमे पावतमे रोमणतमे वत्रतमे हेतमे वचतमे सत्यतमे तत्रतमे तत्तमे तत्तमे क्षेमतमे दधतमे वर्षतमे संपतमे ज्ञाततमे शौचतमे शौचतमे सीरतमे लहतमे मूर्धतमे अमृततमे पुण्यमे नामतमे जीवादतमे दीर्घायतमे समित्रतमे भयतमे स्कंदतमे हेतमे सोषातमे तदतमे मोचतमे शोततमे तमे तत्तमे विततमे अतेजमे शक्तितमे द्वैततमे तत्तमे तेतमे मुक्ततमे रेतमे आयतमे पट्टतमे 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 प्रपंचमे मोहतमे भूयतमे पूर्णतमे पूर्णतमे सिद्धतमे कोयवातमे नंदतमे सत्यमे रिहेतमे वातमे आशाहतमे तुलाहतमे व्यातमे कल्पाहतमे गौतमाहतमे उदराहतमे गौतमनतमे समागाहतमे निवाराहतमे अस्मात्मे मृत्तिकात्मे रेहतमे प्रदातमे दिगदात्मे अनस्पदेतमे हिरण्यतमे समे छेदतमे धामतमे वागजमातमे आवतमे ददतमे मोडपदेतमे ग्रंथपदेतमे ग्रंथोतमे ग्राम्याज उदाहरण्याज ज्ञानगोपनाम तन्निवे विद्यतमे मोदेतमे मोदेतमे वचतमे वचतमे कर्मतमे शक्तिस्तमे तत्तमे एवतमे वेदितमे गदितमे अग्निस्तमे इंद्रजमे शोभतमे इंद्रजमे जयदातमे इंद्रजमे सरस्वती इंद्रजमे मोषातमे इंद्रजमे बृहस्पतितमे इंद्रजमे चित्रजमे इंद्रजमे त्वष्टातमे इंद्रजमे धातातमे इंद्रजमे कृष्णस्तमे इंद्रजमे श्रोतमे इंद्रजमे वदतमे इंद्रजमे विश्वेतमे देवाय इंद्रजमे पृथ्वीतमे इंद्रजमे अंधःतमे इंद्रजमे ज्योतमे इंद्रजमे झतमे इंद्रजमे मोधातमे इंद्रजमे प्रजापतिस्तमे इंद्रजमे धूमजतमे रत्मेतमे धाः वेतमे इंद्रजमे भागवतमे इंद्रध्यामतमे इंद्रवायतमे त्रावणतमे आसनतमे प्रतिप्रस्थानमे शक्रतमे धीर्माणतमे ऐश्वर्यमतमे मनुत्वदीयाः निर्वाहेन्द्रतमादित्यतमे जावित्रतमे धारततमे मोण्डतमे आत्मवततमे हार्योततमे देवतमे वरहेतमे वेदितमे नट्यातमे सदतमे शब्दातमे ग्राभाणतमे तरतमे परवातमे आदिशमनेतमे द्रोणकलशतमे वायभ्याणतमे यत्मात्मे हेतन्मे हर्तात्मे ग्रहात्मे सदतमे पुरोडासाहतमे सदात्मे दुगतमे गालतमे कृतमे गर्मतमे तत्तमे शौर्यतमे प्राणतमे समेततमे पृथ्वीतमे दधतमे ज्योतमे सक्रे विंगले विदिशतमे केणकल्पनामतमे तावतमे स्तवतमे जष्टमे देक्षातमे समर्थमर्धनवर्धनमे होरात्रे होरात्यात्मत्रन्दरमे केणकल्पेतां गर्भाहतमे चातमे वेदमे नित्यवादमे जावेतमे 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 रक्षतमे रक्षातमे यवातमे हेतमे टवातमे टवहितमे कातमे अचातमे ऋषभतमे वेहतमे नट्वातमे देणतमे आयरकिणपदां प्राणायकिणपदां प्राणायकिणपदां ध्यानायकिणपदां साक्षरयकिणपदां स्तोत्रमे किणपदां अनायकिणपदां वायकिणपदां आत्मायकिणपदां यज्ञयकिणपदां एकादमे निश्रतमे पंचतमे सप्ततमे नवतमे एकादशतमे त्रयोदशतमे पंचदशतमे सप्तदशतमे नवदशतमे एकमिकं दशतमे त्रयोदशतमे
पंचमे सतचमे थौचमे भावचमे शौनचमे विकुंचमे सतर्विकुंचमे अष्टाविकुंचमे भाविकुंचमे षट्विकुंचमे हत्वारिकुंचमे सतचत्वारिकुंचमे अष्टाचत्वारिकुंचमे पादश्च प्रथमच्चावदच्च चतुर्थाट्यत्यान्ध्यायच्च दशभवनच्चभवनच्चारुदिच्चाडादिवहर्पुररेक्रेवहत्तदृक्तान्तानि अकमजिषत्रित्वे देवासोहङ्गवात् प्रतिमाधर्ममार्यं ते मधुमणि श्रीमन्दिरं श्रीमदक्षारुदिच्चावृतमुनि देवेभ्यः वाचमुद्यागं सुरजन्याः नित्येभ्यतं वा देवात् अवन्तजपाये वितरणोदन्द ओम आसत्येन समर्थपार्थवेतनमुत्तजाय हरिहरदासनदव्यासपडावत्तन्ने रुद्रजपमुद्दे. So Rudram Chamakam is completed now. Ipo aditya navagrahathila Surya. So now we are going to do So he is going to do Navadaga Homam. Apart from Sani, Rahu and Kedu, he is going to do all the mantras from Sun for all the 9 planets. So please watch it and get the blessings. सत्येनंत सात्मानं हेतनं प्रवृत्तिर्जाय हरिहरदासय मते वयादुनापत्यन्ने अग्निलोदमने हेवादारं श्वेत यमस्य एकसंकृतं एषा विषय भवते प्रशान्तं चतुर्पदाः निष्क्रियदायमक्यमागमय तराय स्पढायमानत्वबन्धो सॉरी मुझे अग्निर्बोधात्मकगतपदे प्रतिज्ञादेवभागुनेतागुनितिन्दे जानापतिदेवान् प्राणवेतनेष्टानप्रदाः क्षेत्रदेवनामेकं दिने यावदे खामत्ववडे द्वादशोऽध्यायते प्रवश्यक्राय भारते बद्धं देवदे जागने जबोधं योधेयान् मनुषान् नगसदृष्टात्माधिकारी इन्द्राणि वासनान्ते महामत्रभं नक्षत्रापरन्दन धामरदेवदे इन्द्रं वंशप्रभामहेतेभ्यः आत्मागमत्र केवलः आप्याय सदमेतये सदतवरण्यं ममावाच सदगदे योरुद्राग्नं व्याप्यवरदेश योरुद्राग्नमणा वैतस्मै रुद्राय नमो नमः सत्यके वेदस्य स्वाहा वेदोः प्रदर्शनोः वेदयन्त्रस्य आप्याय सुमेधस्वरण्यं भालङ्गने अप्वेदोमो प्रतिनन्दनस्य अग्निञ्जवच्छदम् आवश्यकपडदीः गौरीमानकटदेकमते दुर्दिनादपदे अष्टावदे नवदे मूर्तिदेवत्राः करामव्यामन्ने उद्भवत्वा कर्मजाकिकरवट्टाभोदेशकम्येजामैजा मनकर्णकतावद्रपाणमनातागं वेदेनवेदम् इदमट्टचक्रवेदनेधानदेवदं समानपुत्यभागुग्रे कृष्णारामदेवट्नाः रट्टमदेवट्टाचक्रेः तवट्नाजातदेवट्नाः द्रवमदेवट्नामदेवट्टवे स्वा शन्नादेवीदेवट्टे शनिशनि. See, I am going to reveal one secret to every one of you who is watching this homam, including the sponsors. The secret is, for this planet, you can even go to the planets and get the blessing from them. But a very easy method to get complete permanent dissolution of the dosa is to get into the Devadas and Adidevadas of the planet. For example, for Sani, the Devada, Adidevada is Brahma and Shiva. So, Shiva, when you worship Shiva by using Rudram Chamakam or Mahamrityunjaya Japa, will definitely get out of any major issues of Sani in your chart. And for Rahu, you can use Mahasakti, Durga and Nagaraja. So when you use Durga mantra, when you chant Durga mantra on Tuesdays or Fridays with the sadhana, any big issues with related to Rahu planet in your chart will go away like a cloud passing out through the sun. For Ketu, when you have problems with Ketu in your chart, if you worship Mahaganapati and Bhairava, this will give you a complete relief from any major issues of Ketu in your chart. So keeping that in your mind, we are right now we already done Rudra Chamakam for dissolving the effect of Sani in your chart. Now for dissolving the effect of Rahu in the chart, we are going to do Durga Shuktam. And then for Ketu we will use
Mahaganapati. We will for Ketu we will do Mahaganapati. So first we will do Durga Suktam. For Rahu, we already done Rudram Shamakam. For you to Shani complete is Durga. Okay. First you are going to do Shani. So first he is having some Sani mantras. He is telling he is going to do Sani mantra. After that he will do Durga Shuktam to dissolve the problems related to Rahu, and also the Mahaganapati mantra to dissolve the problems related to Ketu. So this is a secret I am giving it to you. You can also do Rudra Abhishekam on Mondays to dissolve all the 3 planets issues in Rahu, Ketu and Shani's issues. The secret is Rudra Abhishekam. On Shani and on every Monday you can do, or in every month you can do on any Monday, or you can ask us to do. We will do Rudra Abhishekam plus Rudram Chamakam plus Mahamrityunjaya as a combined package. We can do it for you to dissolve 3 of these planets effects in your chart. So now we are going to do the homam. Now we are going to do Sri Suktam by invoking Mahalakshmi, and then we will do Purnagavati and Namaskaram for Sri Suktam. So every homam will start with Ganapati homam and then we will end with Sri Suktam to get the complete auspices. Ganapati homam is to remove any obstacles before starting the homam.
And Sri Suktam is to get complete auspiciousness to the sponsors and everyone who is witnessing this. So now we are going to do Sri Suktam and then we will go the final Purnahudi. Sri Suktam now. Om Sri Hiranyavatnam Hiranayam Savanna Rajapacharayam Travanayam Krijaraveda Matlaha Tamba Vidadaveda Lakrimanama Kavini Tatyaviranyamdheyam Nama Pumrishadham Svaha Asam Brahmanapatyavatinath Purvane Yanthevi Pavakta Shemadevi Svaha Amshabdila Hiranya Pragara Mantram Nandi Trittam Prede Apyasudam Uttam Dhantarga Pakve Svaha Tandram Svaha Svaha Nirya Loke Devajatta Udaram Tamapne Vedra प्रेमे रचिता पावने स्वाहा आदित्यवन्ने नवसादि धाता वनस्पति स्तोरचर विवाह तत्सबलानंदानंद मायातर आयाच वाक्या लक्ष्मी स्वाहा उपैतमाम देवदेह केते चमनादः प्रातर्पदोत्तरात्र गंगेति नंदमे स्वाहा सृष्टिभाषामलां देता वलक्वे नाशयामि हम अभोदेव संकत्तवानंदमे ग्रह स्वाहा तन्नद्वारात्रा ऋषालितपट्टाकरेषिणे ईश्वरेकं सर्वोदानांतारकं केते स्वाहा चंद्रां प्रभागां So now it's a Purnahudi Kalaha, the time of your prayers. Please do your prayers now. We will take all your prayers in this Purnahudi, the final offerings which you are going to give to the Lords in Agni. We have invoked Rahu, Kedu and Sani Bhagavan in the Agni. Along with this, we also invoke the Adi Devada and Devada, which is a secret key. They are the who governs the planets. And if you can directly go to Devadas and Adi Devada, the Pala you will get it immediate, because they are the one who controls the planets. So we have done Homam for Mahaganapati to govern and control Kedu Dosa in your chart, Durga Shuktam, Durga Devi's Ashtakam to get your Rahu is used in your chart to get dissolved, and Rudram Shamakam as well as Lord Shiva's mantra to get dissolve your Sani Dev's problems causing in your chart. We have also invoked all the 3 planets and 3 Devadas in this Agni, and we have already invoked Mahalakshmi to give you the complete fruits of this planet without any delay. So now please do your prayers. All your prayers will be submitted to the feet of the Lords who is there in the Agni. So the immediate effect of this yajna will come to you directly by offering your prayers now. Om Ganaham Vayagamatikam Mamahe Kamim Kavina Kapamashtavattamam Yetradham Brahmanam Brahmanatpadahana Brahman Adavete Dhadanam Om Re Mahaganapati Namaha. Please stand up. Please stand up. Sarvameva Apnadi Atayam Vaipo
परिवारेभ्यः सर्वालङ्कारकोटितेभ्यः अग्निरूपवल्लभमहागणपत्यादि समस्त देवताभ्यो नमो नमः। महापूर्णाकृतिं समर्पयामि नाम स्वाहा। औषधे सप्तदे सप्तदिक्पात् सप्तऋषे सप्तधामप्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति सप्तयोनिरावृणद्ध कृतेन स्वाहाग्ने सप्तोदे इदन्न मम। Now the lords have accepted your final offerings. Now we will do namaskaram process. Before that, we will break the coconuts for you. And we will do namaskaram process. We will tell you mantras. Please fall down to the ground. First mantra to you, Sun mantra. Om Channa Devi Ravataya Bhavan Devidehe Kayyar Mitravandanaha Ganaitraya Namaha Prajapate Lattade Danjan Javita Jatani Paritha Bhava Nityamate Jikamattanastave Kachamate Varehina Ganaitraya Namaha Himayya Prattaramagi Jida Gira Vikadribe Shamidanaha Atramandraha Gamidattava Gamena Raja Gamisha Mahadayatva Ganaitraya Namaha. Now Rahu mantra for you. Kayadas Chitrahamodi Sadavarkasakaha Kayadaya Vratha Ragave Namaha Ayango Rastanagame Sasaran Madramanaha Idananja Prayaritu Vasvaha Ragave Namaha Ayango Rastanagame Sasaran Madramanaha Idananja Prayaritu Ragave Namaha Ayango Ragave Swaha. Now Ketu mantra. Now please take the namaskaram. Please take the namaskaram now. Come. Now we are going to transfer the Agni to Jala, and then we will get you the final Deepardhana. Final Deepardhana we will show you. First we will transfer the Agni to Jala.